सर्वेभ्यः नमो नमः। प्रिय विद्यार्थिनः, संस्कृत वाङ्मय कलांशे भवतां सर्वेषामपि हार्दं स्वागतम्। अद्य वयं नीतिशतकम् आधारीकृत्य पञ्चम षष्ठम् इति श्लोकद्वयं पठामः। प्रारम्भं कुर्मः। लभेत सिक्तासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दित कदाचिदपि पर्यटन् छसविषाणमासादयेत् न तु प्रतिनिविष्ट मूर्खजनचेत्तमाराधयेत्। अत्र पृथ्वी नामकं छन्दः अस्ति। एतस्मिन् छन्दसि सगणः, प्रथमं जगणः, सगणः, जगणः, सगणः, जगण सगण जगण सगण यगण एवं पञ्चगणाः भवन्ति। पुनः लघु गुरु भवति। एवं आहत्य 17 वर्णात्मकं वर्णिकं छन्दः इदमस्ति। लभेत सिक्तासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दित कदाचिदपि पर्यटन् छसविषाणमासादयेत् न तु प्रतिनिविष्ट मूर्खजनचेत्तमाराधयेत्। एतस्य पदच्छेदं कुर्मः। लभेत विधिलिङ्गलकारे अस्ति एतत् पदम्। सिकतासु, सिकता शब्दस्य बहुवचनान्तं सप्तमी मध्ये अस्ति एतत् पदम्। तैलम अपि यत्नतः तसिलन्तं पदमस्ति। यत्नतः पीडयन् क्षत्री प्रत्यांतं पदमस्ति। पीड धातु क्षत्री प्रत्ययः पीडयन्। पिबेत च विधिलिङ्ग लकार संभावनायामस्ति अत्र। पिबेत च श्चुत्व संधि अपि अस्ति। मृगतृष्णिकासु, मृगतृष्णिकासु सप्तम्यन्तं। मृगः एव तृष्णिका, तासु मृगतृष्णिकासु। सलिलं पिपासया अर्दितम्, पिपासया अर्दितम्। तृतीय तत्पुरुषे अस्ति अत्र। पिपासया अर्दितः। कदाचित् अपि जस्तु संधि अस्ति अत्र। पर्यटन शस नकारस्य यकारश्चत्वश्चत्व संधि अस्ति अत्र। पर्यटन शस छत्वं भवति। नकारस्य यकारं यकारः श्चुत्वं भवति। छश विषाण, छसस्य विषाणः छस विषाणः तं छश विषाणं। षष्ठी समासे अस्ति यत् षष्ठी तत्पुरुषः। आसादयेत् विधिलिङ्गलकारस्य प्रथम पुरुष एकवचनमस्ति। न तु प्रतिनिविष्ट मूर्ख, प्रतिनिविष्टश्चासौ मूर्खजनः कर्मधारय अस्ति। प्रतिनिविष्ट मूर्खश्चासौ जनः, प्रतिनिविष्ट मूर्खजन उभयत्रापि कर्मधारय अस्ति अत्र। प्रतिनिविष्ट मूर्खजनस्य चित्तं, प्रतिनिविष्ट मूर्खजन चित्तं षष्ठी अस्ति अत्र। आराधयेत् एवमत्र पदसामान्य परिचय अस्ति। एतस्य श्लोकस्य प्रसंगे अस्ति सर्वाणि असंभवानि कार्याणि कर्तुं शक्यन्ते परन्तु दुराग्रह आविष्ट मूर्ख जनचित्तं कदापि आराधयितुं न शक्यते। असंभवानि कार्याणि, अत्र अतिशयोक्ति अस्ति। रूपकम् अपि अस्ति अत्र मृगतृष्णिकासु इति पदे। असंभवानि कार्याणि अपि कर्तुं शक्यन्ते इति अत्र वर्णितमस्ति। अतः अतिशयोक्ति अत्र अलङ्कारः अस्ति। मूर्खजनस्य चित्तं कथमपि आराधयितुं न शक्यते। एतस्य अन्वयं पश्यामः। यत्नतः पीडयन्
सिकतासु तैलम अपि लभेत। एकम। पिपासार्दितः मृगतृष्णिकासु सलिलम पिबेत। पिबेत कदाचिदपि पर्यटन सस्य विषाणम आसादयेत् च। ये त्रीणि संभवानि कार्याणि सन्ति। तु प्रतिनिविष्ट मूर्ख जन चित्तम न आराधयेत्। यत्नतः अर्थात प्रयत्नात्, यत्नपूर्वकम। पीडयन इत्युक्ते मर्दयन। सिकतासु अर्थात बालुकासु। सिकता भवति बालू। हिंदी भाषायां रेत इति वदन्ति। तैलम अपि, स्नेहम अपि। स्नेह शब्द पुल्लिंगे भवति तर्हि स्नेह प्रीति पर्याय भवति। स्नेह शब्द यदि नपुंसकलिंगे प्रयुज्यते स्नेहम तर्हि तेल पर्याय रूपेण प्रयुज्यते। तो स्नेहम अपि लभेत, लब्धुम प्रभवेत अथवा लब्धुम शक्येत। प्रयत्नः यदि क्रियते, प्रयत्नपूर्वकं मर्दयन् कश्चन जनः, कश्चित् परिश्रमी जनः सिकतासु तैलमपि प्राप्तुं शक्नोति। पिपासार्दितः अर्थात पिपासा द्वारा पीड़ितः, अर्दितः। तृष्णार्दितः मृग तृष्णिकासु, मृग मरीचिकासु अर्थात यत्र केवलं मरुस्थलमेव मरुस्थलमस्ति तत्रापि सलिलं जलं पिबेत्, पातुं शक्नुयात्। मरुस्थलीय क्षेत्रेषु अपि मृगतृष्णिका तत्र केवलं भ्रमः एव भवति। तादृशेषु स्थलेषु अपि सलिलपानं कर्तुं शक्नुयात्। कदाचित् अपि, कर्हिचित् अपि, कस्मिन्नपि समये पर्यटन भ्रमण पर्यटनम कुर्वन् सस्य विषाणम, शसस्य अथवा शशकस्य श्रृंगम, विषाणनम श्रृंग, श्रृंगम आसादयेत् प्राप्तुं शक्नुयात्। तु किंतु दुराग्रहाविष्ट मूर्ख जनचित्तम, दुराग्रह द्वारा युक्त, दुराग्रही जनस्य, मूर्ख जनस्य, दुराग्रहाविष्ट, दुराग्रह युक्त मूर्ख जनस्य, मूढ़ मनुष्यस्य चित्तम, चेतः, मनः न आराधयेत्, प्रसादयितुं समर्थो न भवेत्। अर्थात प्रयत्न पूर्वकम ये पीडयन मर्दयन बालुकासु तैलम निष्कासयितुं मनुष्यः समर्थः भवितुं शक्नोति। कश्चन अत्यंत पिपासु जनः मृगतृष्णिकासु, यत्र केवलं संभावना मात्रं भवति, मरुस्थलादि प्रदेशेषु सलिलं जलं पातुं शक्नुयात्। कदाचिदपि पर्यटन शशविषाणं, शशस्य विषाणाः न भवन्ति, शशकस्य विषाणाः संभवतः न भवन्ति, कदापि केनापि न दृष्टाः। किन्तु यदि कदाचित् अत्र अतिशयोक्ति वर्णिता अस्ति, अतः शस्य विषाणमपि प्राप्तुं शक्नुयात्। किन्तु दुराग्रह युक्त जनस्य चित्तं कदापि आराधयितुं, प्रसीदतुं कश्चन समर्थो न भवेत्, भवितुं न शक्नोति। अतः अत्र अतिशयोक्ति अस्ति। भावार्थं पश्यामः। कोऽपि मानवः प्रयत्नात् मर्दयन् बालुकासुपि तैलं प्राप्तुं समर्थो भवेत्। तृष्णातुरः जनः, पिपासु जनः मृगमरीचिकासु जलं पातुं शक्नुयात्। सर्वत्र भ्रमन् कदाचिदपि शशकस्य श्रृंगं लब्धुं समर्थो भवेत्, परन्तु दुराग्रही जनस्य, मूर्खस्य प्रसादने, तस्य प्रसन्नतायां न कोऽपि समर्थो भवेत्, समर्थः न भवति। व्याकरणम् अस्माभिः पूर्वं चर्चा कृता एव। छन्दे अस्ति यत्र पृथ्वी, एतस्मिन् पृथ्वी नामके छन्दे जगण, सगण, जगण, यगण, लघु, गुरु एवं 17 वर्णाः भवन्ति। भवन्तः जगण, सगण, जगण, सगण, यगण, लघु, गुरु
एवं 17 वर्णात्मकम् इदं छन्दः अस्ति। अलङ्कारे अस्ति अत्र रूपक पुनः अतिशयोक्ति अलङ्कारः। इदानीम् अग्रिमं श्लोकं पठामः। व्यालम् बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमा प्रान्तेन सन्नह्यते माधुर्यं जलबिन्दुना रचयितुं क्षाराम्बुदेरीहते नेतुं वाञ्छति यः खलान् पथि सताम् सूक्तैः सुधास्यन्दिभिः व्यालम् बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिं शिरीषकुसुमा प्रान्तेन सन्नह्यते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सताम् सूक्तैः सुधास्यन्दिभिः। प्रिय विद्यार्थिनः, अत्र शार्दूल विक्रीडितं नाम छन्दः अस्ति। अस्य लक्षणमस्ति सूर्याश्वैर्यदिमा सजौ सततगा शार्दूलविक्रीडितम्। सूर्य अर्थात 12 अश्व सप्त एवं 12 सप्तपरि यति अस्ति अत्र। यदि मा स ज गौ सततगा स त त ग एवमत्र गणाः भवन्ति। 12 सप्तपरि विरामः भवति। बहु उत्तमं गेयं छन्दः अस्ति। पदच्छेदं कुर्मः। व्यालं बाल मृणाल तन्तुभिः असौ ऋतुसन्धिः अस्ति अत्र। बालश्चासौ मृणालः बालमृणालः बालमृणालस्य तन्तु बालमृणालतन्तु तदाभि तैः तन्तुभिः एवमत्र समासः अस्ति। रोद्धुं तुमुन् प्रत्यान्तं रुदु धातु तुमुन् प्रत्यान्तं पदमस्ति। तुमुन् प्रत्यान्त पदम् अव्ययं भवति। सम उद्जृम्भते जस्त्वं चत्वमस्ति अत्र उज्जृम्भते। छिद धातु तुमुन् प्रत्यय छेत्तुं वज्रम एव मणिः वज्रमणि तम वज्रमणि कर्मधारय अस्ति अत्र उपकर्मधारयः। शिरीषकुसुम प्रान्तेन शिरीषस्य कुसुम शिरीषकुसुमस्य प्रान्त शिरीषकुसुम प्रान्त तेन शिरीषकुसुम प्रान्तेन तत्पुरुषः अस्ति अत्र षष्ठी। समनह्यते सन्नह्यते माधुर्यं से प्रत्यान्तं पदमस्ति एतत्। मधुर शब्दात् वर्णदृढादिभ्यो द्वारा से भवति अत्र। मधुनः बिंदु मधुबिंदु तेन मधुबिंदुना षष्ठी समासः है। रचयितुं रच धातु तुमुन् प्रत्यय अस्ति अत्र। क्षार अम्बुधेः क्षारश्चासौ अम्बुधिः क्षारस्य क्षार संबंधी अम्बुधिः अत्र षष्ठी अपि भवितुं शक्यते। क्षार अम्बुधे दीर्घ संधिः अस्ति अत्र। अम्बुधेः ईहते ऋत्वमस्ति अत्र। नी धातु तुमुन् प्रत्ययकरणेन नेतुमिति रूपं भवति। वाञ्छति यः खलान् पथि अत्र तुमुनन्त पदानि बहूनि सन्ति। रोद्धुं छेत्तुं रचयितुं नेतुं खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः। सुधायाः सन्धि सुधास्यन्ति ताभिः सन्धिभिः षष्ठी समासः अस्ति। एतस्य प्रसंगे अस्ति अत्र महाकविना भर्तृहरिणा विरचिते श्लोके वर्णितमस्ति यद् दुष्टजनानाम् उपरि सुभाषित वचनानाम् सुभाषितस्य वा कोऽपि प्रभावः न भवति।
दुष्टानाम् उपरि सुभाषित वचनानां प्रभावे न भवति इति अत्र बहु सम्यक्तया वर्णितमस्ति। अन्वयं कुर्मः। यह खलान् सुधाशन्दिभिः सूक्तैः सतां पथि नेतुं वाञ्छति असौ बाल मृणाल तंतुभिः व्यालं रोद्धुं समुज्जृम्भते शिरीष कुसुम प्रांतेन वज्रमणिं छेत्तुं सन्नह्यते मधुबिंदुना क्षाराम्बुदेः माधुर्यं रचयितुम् ईहते। अत्र वस्तुतः उपमा नास्ति, किन्तु एतस्य उपमायां परिकल्पना अस्ति। निदर्शनात्र अलङ्कारः अस्ति। उपमावत् कल्पना क्रियते, परिकल्पना अस्ति, उपमायां समाप्ति अस्ति। अत्र कि यह खलान सुधा सिंदेवी, यह कोपी मनुष्य है, खलान अर्थात खल जनान, दुष्ट जनान, सुधा सिंदेवी, सुधा नाम अमृत, सुधा अमीय पीयूषम, अमृत संधि भी पृषद भी अमृत वर्षि भी अमृत वर्षाम कुर्वद भी सूक्तैः सुभाषित वचनैः प्रयोक्तिभिः सताम पथि सज्जनानां पथे मार्गे अध्वनि नेतुम प्रापयितुम वांछति इच्छति। अर्थात कोपी मनुष्य यदि एवं वांछति कि एते दुष्ट जनाः अमृत वर्षी सुभाषित वचनैः सन्मार्गम आगच्छेयु, तो सह जन, असौ जन है, असौ अयम जन है, ऐसे जन है, बाल मृणाल तंतुभिः कोमल कमल सूत्रैः, बाल मृणाल भवति कोमल कमल, तस्य तंतुभिः सूत्रैः व्यालम, व्याल भवति दुष्ट है, मतंगज है, दुष्ट गज है, तम व्यालम गजम मदशीलम गजम रोद्धुम नियंत्रिकर्तुम बद्धुम समुज्जृम्भते प्रयतते, प्रयतते प्रयत्नं करोति। अर्थात बहु कठिनं कार्यमस्ति एतत्। बाल मृणाल तंतुभिः विशालं मदशीलं गजं नियंत्रीकर्तुम् इच्छति। यदि अमृत वचने दुष्ट जनम सज्जनम कर्तुम् इच्छति कश्चित् जनः, तर्हि एतत् कार्यं तथैव अस्ति यथा बाल मृणाल तंतु द्वारा कोमल कमल सूत्र द्वारा दुष्ट गजस्य वशीकरणं कर्तुम् इच्छति। तत्र किञ्चित् समानता दृश्यते। वस्तुतः अत्र उपमा नास्ति, किन्तु उपमायां परिकल्पना अस्ति, अतः निदर्शनालङ्कारः अस्ति। शिरीष कुसुम प्रान्तेन, अत्यंत कोमल शिरीष पुष्पं भवति, तस्य प्रान्तभागेन अग्रभागेन वज्रमणिं कठोर हीरकमणिं, हीरा इति भवति, अत्यन्तं कठोरः भवति, तत्र वज्रमणिं वज्र नामक रत्नं छेत्तुं वारयितुं, छेदनं तस्य छिद्रं कर्तुं सन्नह्यते, चेष्टते, चेष्टां करोति, इच्छति। एतत् कार्यं तथैव अस्ति यथा कोमल शिरीष पुष्पस्य अग्रभाग द्वारा, एवं विचारे करोति अग्रभागः तीक्ष्णः भवति, किन्तु शिरीष पुष्पस्य अग्रभागः बहु सरलः, बहु कोमलः अस्ति, तो अत्यंत कोमल शिरीष पुष्पस्य अग्रभागेन वज्रमणिं छेत्तुम् इच्छति, कर्तयितुं विदारयितुम् इच्छति। मधुबिंदुना, मधु पृषदा, मधु इत्यस्य पृषता बिंदुना, मधुकणेन, क्षाराम्बुदेः, क्षार सागर अस्ति, क्षारणं लवणाम्बुदी अस्ति, लवणसागरे अस्ति, तस्य लवण समुद्रस्य लवणसागरस्य माधुर्यं रचयितुम् ईहते, तस्य मधुरतां विधातुम् अभिलषति, इच्छति। एक शहद बिंदु द्वारा समस्त लवण सागरः मिष्टः भवेत्, माधुर्यं प्राप्नुयात्, मधुरताम् अधिगच्छेत्। एक शहद बिंदु द्वारा, एक सामान्य सुभाषित वचन द्वारा यह दुष्ट जन अस्ति, यस्य शरीरे दुष्टता अत्यंतम अत्यधिक मात्रायां पूरिता अस्ति, तादृशं दुष्ट जनम एक सामान्य अमृतवर्षी
सुभाषित वचन द्वारा तस्य चित्तम आराधयितुं न शक्यते, दुष्टजनानाम् उपरि सुभाषित वचनानां प्रभावः न भवति। एतानि तथा कार्याणि तथैव सन्ति यथा कश्चन जनः अमृतवर्षि सुभाषित वचनैः सज्जनानां मार्गं नेतुं यदिच्छति, एतत् कार्यं तथैव असम्भवम् अस्ति यथा कश्चित् कोमल कमल सूत्र द्वारा दुष्ट गजं बद्धुमिच्छति। शिरीष अत्यंत कोमल शिरीष पुष्पाग्रेण वज्रमणिं विदारयितुमिच्छति, और मधु बिंदु द्वारा लवण सागर, लवणस्यैव सागरे अस्ति तं लवण सागरं क्षीर सागरे परिवर्तयितुमिच्छति अथवा मधुर सागरे परिवर्तयितुमिच्छति। एतत् अत्यन्तं कठिनं कार्यम्। अतः उपमायां परिकल्पना करणात् अत्र निदर्शनालङ्कारः अस्ति। यो जनः भावार्थं पश्यामः, यो जनः दुष्टजनान् प्रियवचनैः सज्जनमार्गे नेतुम् अभिलषति, सः जनः कोमलैः पङ्कजसूत्रैः उन्मत्तं गजं बद्धुमिच्छति। इच्छां तु करोति किन्तु एतत् कार्यं सम्भवं नास्ति। कोमल शिरीष पुष्पाग्रभागेन कठिनं हीरकं भेत्तुम् अभिलषति, विदारयितुम् अभिलषति। तथा च मधुकणेन लवणार्णवस्य, लवण अर्णव, अर्णव सागर, लवणार्णवस्य क्षार सागरस्य, क्षार समुद्रस्य मधुरतां रचयितुं वाञ्छति, माधुर्यं रचयितुं निर्मातुं विदधातुम् इच्छति इति। व्याकरणं मधुरस्य रुद्धातु तुमुन् प्रत्ययनि तुमुन् रचयितुं तुमुन् इति अस्माभिः पूर्वं पदपरिचयकाले चर्चा कृता आसीत्। शार्दूलविक्रीडितम् अत्र छन्दः अस्ति, नामकः अत्र अलङ्कारः अस्ति। अस्तु, भवद्भ्यः सर्वेभ्यः नमो नमः। पुनः अग्रिम श्लोकान् स्वीकृत्य अहं भवतां सेवायां समुपस्थितो भवामि। भवन्तः सर्वे एतयोः द्वयोः अपि श्लोकयोः गायनाभ्यासं कृत्वा गृहकार्यमपि यदि अपेक्षते, विद्यार्थिनां कृते गृहकार्यम् अत्यन्तम् आवश्यकं भवति। राज्यसर्वकारस्य निर्देशानुसारं गृहकार्यं करणीयमेव। अस्तु, पुनः मिलामः। नमो नमः।